हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaaya. श्रीमन्नारायणीयं दशकं 32 श्लोका 4. योगप्रभावात् भवत् आज्ञया एव योगप्रभावात् भवदाज्ञयैव नीतः ततः त्वं नीतस्ततस्त्वं मुनिना पयोधिम् नीतस्ततस्त्वं मुनिना पयोधिम् योगप्रभावाद् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टः अमुना पृष्टो मुना कल्पदिदृक्षुम् एनम् पृष्टो मुना कल्पदिदृक्षुमेनम् सप्त आहम् आस्व इति सप्ताहमास्वेति वदन् अयासीः सप्ताह्वमास्वेति वदन्नयासीः पृष्टो मुना कल्पदिदृक्षुमेनम् सप्ताहमास्वेति वदन्नयासीः योगप्रभावाद् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टो मुना कल्पदिदृक्षुमेनम् सप्ताहमास्वेति वदन्नयासीः योगप्रभावाद् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टो मुना कल्पदिदृक्षुमेनम् सप्ताहमास्वेति वदन्नयासीः योगप्रभावाद् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टो मुना कल्पदिदृक्षुमेनम् सप्ताहमास्वेति वदन्नयासीः योगप्रभावाद् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टो मुना कल्पदिदृक्षुमेनम् सप्ताहमास्वेति वदन्नयासीः।